देवी कवचम 40, 41, 42 and 43. राजद्वारे महालक्ष्मीर्विजया सर्वतस्थिता. राजद्वारे महालक्ष्मीर्विजया सर्वतस्थिता. रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयंती पापनाशिनी. रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयंती पापनाशिनी. पदमेकं न गच्छेत्तु यदिच्छेच्छुभ छेगे छावत्तु छूगे छावत्तु. यदिच्छेच्छुभमात्मनः कवचे नावृतो नित्यं यत्र यत्रैव गच्छति. पदमेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति. तत्र तत्रार्थलाभश्च विजयः सार्वकार्मिकः. यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम्. तत्र तत्रार्थलाभश्च विजयः सार्वकार्मिकः. यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम्. राजद्वारे महालक्ष्मीर्विजया सर्वतस्थिता. रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयंती पापनाशिनी. पदमेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति. तत्र तत्रार्थलाभश्च विजयः सार्वकार्मिकः. यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम्. देवी कवचम 44, 45 and 46. परमैश्वर्य मतुलं प्राप्स्यते पागे सावत्तु यावत्तु प्राप्स्यते भूतले पुमान्. निर्भयो जायते मर्त्य ಸಂಗ್ರಾ. ಮರ್ತ್ಯ ಪಕ್ಕದಲ್ಲಿ ವಿಸರ್ಗ ಬಂದಿರೋದ್ರಿಂದ ಸಾನ ಒತ್ತಿ ಹೇಳಬೇಕು. ಮರ್ತ್ಯ ಸಂಗ್ರಾ ಮೇಶ್ವ ಪರಾಜಿತಃ. परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान्. निर्भयो जायते मर्त्यः सङ्ग्रामेष्व पराजितः. त्रैलोक्ये तु भवेत् पूज्यः कवचे नावृतः पुमान्. इदन्तु देव्या कवचं देवानामपि दुर्लभम्. त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्. इदन्तु देव्याः कवचं देवानामपि दुर्लभम्. यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्व पराजितः. यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्व पराजितः. परमेश्वर्यमतुलं प्राप्स्यते भूतले पुमान्. निर्भयो जायते मर्त्यः सङ्ग्रामेष्व पराजितः. त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्. इदन्तु देव्याः कवचं देवानामपि दुर्लभम्. यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्व पराजितः.